दशमी कक्षा षष्ठः पाठः युग्ममाला कंठस्थीकरणार्थं यथा चतुर्भिः कनकं परीक्षते निघर्षणच्छेदनतापताडनैः तथा चतुर्भिः पुरुषः परीक्षते श्रुतेन शीलेन गुणेन कर्मणा यत्र विद्वज्जनो नास्ति श्लाघ्यस्तत्राल्पधीरपि निरस्तपादपे देशे एरण्डोऽपि द्रुमायते यदा किञ्चिज्ञोऽहं द्विपैव मदान्धं समभवं तदा सर्वज्ञोऽस्मीत्यभवद्लिप्तं मम मनः यदा किञ्चित् बुधजनसकाशादवगतं तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः तावद् भयाद्भिः भेतव्यं यावद् भयं मनागतम् आगतं तु भयं वीक्ष्य नरः कुर्याद् यथोचितम् उत्तमो नातिवक्ता स्यात् तदमो बहुभाषते सुवर्णेन ध्वनिता दृक्कासे प्रजायते यादृशं वपते बीजं क्षेत्रमासाद्य कर्षकः सुकृते दुष्कृते वापि तादृशं लभते फलम्।